अद्य अस्मिन् वर्गे वयं कृत्प्रत्ययानां विषये कृदन्तशब्दानां च विषये अध्ययनं करिष्यामहे। कृत्प्रत्ययाः के तेषां प्रयोगाः कस्मिन् अर्थे कस्यां स्थितौ कथं भवन्ति एतत् सर्वम् अद्य वयं विस्तारेण पश्यामः। यदि कुत्रापि संशयः अस्ति तर्हि प्रश्नम् अवश्यं पृच्छतु। चैट् द्वारा अपि प्रष्टुं शक्यते, तत्र हैंगआउट मध्ये अपि प्रष्टुं शक्यते। प्रारंभे वन्दनश्लोकौ पठामः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। संस्कृतभाषायां वाक्यम् इत्युक्ते पदानां समूहः इति वयं सर्वे जानीमः। यथा रामः वनं गच्छति इत्यस्मिन् वाक्ये रामः वनं तथा गच्छति एतानि सर्वाणि पदानि सन्ति। एतत् नित्यं स्मर्तव्यं यत् वाक्ये केवलं पदानाम् एव प्रयोगः भवितुम् अर्हति, अपदानां प्रयोगः कदापि न करणीयः। पदानां निर्माणं कथं भवति इति चिन्तयामश्चेत् प्रकृत्या सह प्रत्ययस्य योजनं कुर्मः तदा पदानि सिद्ध्यन्ति। यथा रामौ इति पदं पश्यामः चेत् राम इति प्रकृतिः, औ इति प्रत्ययः, तयोः मेलनेन रामौ इति पदं सिद्ध्यति। अतः प्रकृतिः प्लस प्रत्ययः इज इक्वल टू पदम् इति वक्तुं शक्यते। प्रकृतिः द्वेधा अस्ति, प्रातिपदिकं तथा धातुः। तथैव पदम् अपि द्वेधा दृश्यते, नामपदं तथा क्रियापदम्। अतः एतेषां समीकरणं कथं लेखितुं शक्नुमः? प्रातिपदिकं प्लस सुप् प्रत्ययः इज इक्वल टू नामपदं, यथा राम प्लस औ इज इक्वल टू रामौ। धातुः प्लस तिङ् प्रत्ययः इज इक्वल टू क्रियापदं, यथा अस् प्लस ति इज इक्वल टू अस्ति। अनेन प्रकारेण सुबन्तपदानाम् इत्युक्ते नामपदानां तथा तिङन्तपदानाम् इत्युक्ते क्रियापदानां निर्माणं भवति। अतः वयं किं दृष्टवन्तः? पदं वा नामपदं भवति वा क्रियापदं भवति, तत्र तृतीयः भेदः नास्ति। प्रकृतिः अपि प्रातिपदिकं भवति, नो चेत् धातुः भवति। प्रत्ययानां तु सप्त भेदाः सन्ति। सनादिप्रत्ययाः, विकरणप्रत्ययाः, कृत् प्रत्ययाः, तिङ् प्रत्ययाः, सुप् प्रत्ययाः, स्त्री प्रत्ययाः तथा तद्धित प्रत्ययाः। अतः पदानां प्रकारद्वयं, प्रकृतेः प्रकारद्वयं, प्रत्ययानां तु सप्त भेदाः सन्ति। अतः प्रारम्भे एतेषां सप्त भेदानां विषये किञ्चित् ज्ञात्वा अग्रे कृत् प्रत्ययानां तथा कृदन्तशब्दानां विस्तारेण अध्ययनं कुर्मः। अतः अत्र किं दर्शितमस्ति? चित्रस्य उपरि अर्धभागे प्रातिपदिकं तथा धातुः इत्युक्ते प्रकृतेः स्वरूपं निर्दिष्टमस्ति। अधोभागे तु पदस्य स्वरूपम् इत्युक्ते नामपदं तथा क्रियापदम् इति दर्शितमस्ति। अत्र किं कुर्मः? एरोस् तेषां प्रयोगं कृत्वा, शराणां प्रयोगं कृत्वा तत्र प्रत्ययानां योजनं कथं करणीयम् इति पश्यामः। प्रातिपदिकं तथा नामपदम् एतयोः मध्ये सुप् प्रत्ययः आगच्छति इति वयं सर्वे जानीमः। प्रातिपदिकं प्लस सुप् प्रत्ययः इज इक्वल टू नामपदम्। तथैव धातोः विषये किं वक्तुं शक्नुमः? धातुः प्लस तिङ् प्रत्ययः इज इक्वल टू क्रियापदं। प्रायः तत्र विकरणप्रत्ययः अपि आगच्छति, अतः धातुः प्लस विकरणप्रत्ययः प्लस तिङ् प्रत्ययः इज इक्वल टू क्रियापदम् इति वक्तुं शक्यते। यथा नृत् प्लस य, चतुर्थगणस्य विकरणं य, प्लस ति नृत्यति इति विकरणप्रत्ययः प्लस तिङ् प्रत्ययः। नो चेत् भविष्यत्कालस्य उदाहरणं पश्यामश्चेत् दा प्लस स्य प्लस ति, तत्रापि स्य इति लृट् लकारस्य विकरणप्रत्ययः, दास्यति इति तिङ् प्रत्ययः, दास्यति इति रूपं सिद्ध्यति। अतः सुप्रत्ययानां प्रयोगः प्रातिपदिकैः सह भवति, विकरणस्य तथा तिङ् प्रत्ययानां प्रयोगः धातुभिः सह भवति। एतत्तु प्रायः वयं सर्वे पूर्वमेव जानीमः। अग्रे पश्यामः
सनादि नाम कश्चन प्रत्ययः अस्ति, प्रातिपदिकं प्लस सनादि प्रत्ययः इज इक्वल टू धातुः इति तत्र समीकरणं भवति। इत्युक्ते सनादि प्रत्ययानां प्रयोगः प्रातिपदिकैः सह क्रियते, तेषां योजनेन धातोः निर्माणं भवति। एकम् उदाहरणं ददामि। पुत्रम् आत्मानम् इच्छति इत्यस्मिन् अर्थे द वन हु वांट्स अ सन फॉर हिमसेल्फ और हरसेल्फ इत्यस्मिन् अर्थे पुत्र इत्यस्य शब्दस्य काम्यच् इति कश्चन सनादि प्रत्ययः भवति। तत्र पुत्र प्लस काम्यच् इज इक्वल टू पुत्रकाम्य इति धातोः निर्माणं भवति। अग्रे तत्र तिङ् प्रत्ययानां योजनं कृत्वा पुत्रकाम्यति, पुत्रकाम्यतः, पुत्रकाम्यन्ति इति उदाहरणानि इति रूपाणि भवन्ति। अतः उदाहरणं किं? दशरथः पुत्रम् आत्मानम् ऐच्छत्, अतः दशरथः पुत्रकाम्यति इति वयं वक्तुं शक्नुमः। पुत्रकामेष्टि यज्ञं कृतवान् इति रामायणे लिखितमस्ति। पुत्रकाम्यति इत्युक्ते पुत्रम् आत्मानम् इच्छति। अनेन प्रकारेण 12 सनादि प्रत्ययाः सन्ति, तेषां प्रयोगः भवितुं अर्हति। सनादि प्रत्ययानां धातुभिः अपि प्रयोगः भवितुम् अर्हति। धातु प्लस सनादि प्रत्ययः इज इक्वल टू धातुः इति अपि वक्तुं शक्यते। यथा णिच् इति सनादि प्रत्ययः अस्ति, पठ प्लस णिच् इज इक्वल टू पाठय इति पुनः धातोः निर्माणं भवति। अनन्तरं पाठयति, पाठयतः एतानि रूपाणि तत्र भवितुं शक्यन्ते। अतः सनादि प्रत्ययानां विषये किं ज्ञातव्यं? केचन सनादि प्रत्ययः प्रातिपदिकेभ्यः आगच्छति, केचन सनादि प्रत्ययः धातुभ्यः आगच्छन्ति, परन्तु तेषां योजनेन केवलं धातोः एव निर्माणं भवति। एतत्तु सर्वं सनादि प्रत्ययानां विषयः अभवत्। चतुर्थः प्रत्ययः अस्ति पंचमः। सुप् अभवत्, तिङ् अभवत्, विकर्ण अभवत्, सनादि अभवत्। पंचमः प्रत्ययः अस्ति स्त्री प्रत्ययः। स्त्री प्रत्ययाः प्रातिपदिकेभ्यः एव आगच्छन्ति, तत्र केवलं लिंग परिवर्तनं कृत्वा पुनः प्रातिपदिकस्यैव निर्माणं भवति। यथा कर्तृ इति प्रातिपदिकम् अस्ति, द वन हु डज, कर्तृ। तत्र नीट् इति स्त्री प्रत्ययं योजयामश्चेत् कर्त्री इति पुनः प्रातिपदिकस्यैव निर्माणं भवति। प्रातिपदिकं स्वीकृत्य तस्य स्त्रीलिङ्गवाचिनं रूपं कर्तुं स्त्री प्रत्ययानां प्रयोगः भवति। अन्यदुदाहरणं कौसल्य इति पुल्लिङ्गः शब्दः, तत्र चाप् इति स्त्री प्रत्ययं योजयामश्चेत् कौसल्या इति स्त्री प्रत्ययान्तं प्रातिपदिकं सिद्ध्यति। तत्र अनन्तरं सुप्रत्ययस्य प्रयोगं कृत्वा कौसल्या, कौसल्ये, कौसल्याः, कौसल्यया एतानि सर्वाणि रूपाणि सिद्ध्यन्ति। एतत्तु अस्ति स्त्री प्रत्ययानां विषये। अन्यः एकः प्रत्ययः अस्ति तद्धित प्रत्ययः। तद्धित प्रत्ययः अपि प्रातिपदिकेभ्यः एव आगच्छति, पुनः तेषां योजनेन प्रातिपदिकस्य एव निर्माणं भवति। यथा कुन्तेः अपत्यं पुमान् इत्यस्मिन् अर्थे कुन्ती इति प्रातिपदिकमस्ति, तस्य अण् इति प्रत्ययः भवति। अण् इति तद्धित प्रत्ययः, अपत्यं पुमान् द मेल चाइल्ड इत्यस्मिन् अर्थे एषः प्रत्ययः भवति। कुन्तेः अपत्यं पुमान्, अतः कुन्ती प्लस अण् कौन्तेय। अन्यदुदाहरणं पश्यामश्चेत् नावातरति, द वन हु फ्लोट्स यूजिंग अ नौका। नावातरति इत्यस्मिन् अर्थे नौ इति शब्दस्य ठञ् इति प्रत्ययः भवति। तत्र नाविकः, नाविक इति प्रातिपदिकस्य निर्माणं भवति। अनन्तरं पुनः तस्य सुप्रत्ययं कृत्वा नाविकः, नाविकौ एतानि रूपाणि सर्वाणि सिद्ध्यन्ति। एतत् सर्वम् अभवत् अन्येषां सर्वेषां प्रत्ययानां विषये। कृत् प्रत्ययः अवशिष्टः अस्ति। कृत् प्रत्ययः यस्य विषये अद्य विस्तारेण पश्यामः, सः प्रत्ययः धातुभ्यः भवति। धातोः कृत् प्रत्ययेन सह योजनं कृत्वा प्रातिपदिकस्य निर्माणं भवति। अतः पश्यतु, सनादि प्रत्ययः प्रातिपदिकेन सह आगच्छति, धातोः निर्माणं कुर्वन्ति। कृत् प्रत्ययः धातुना सह आगच्छति, प्रातिपदिकस्य निर्माणं करोति। किम् उदाहरणं? बहूनि उदाहरणानि सन्ति, अद्य पश्यामः। नम इति धातुः अस्ति, तत्र क्त इति कृत् प्रत्ययस्य निर्माणं कृत्वा नत इति प्रातिपदिकस्य निर्माणं भवति। अनन्तरं नतः, नतौ, नताः, नो चेत् नतं, नते, एतानि सर्वाणि तस्य सुप्रत्ययन्तरूपाणि भवितुम् अर्हन्ति।
अतः किं ज्ञातव्यं, संस्कृतभाषायां ये के सर्वे प्रत्ययाः सन्ति तेषां केवलं 7 भेदाः सन्ति, तेषां सर्वेषां परस्परसम्बन्धाः अत्र निर्दिष्टाः सन्ति. The relations between all the pratyas that occur in Sanskrit are shown in this diagram. अत्र किं ज्ञातव्यं, here you can also do recursive calls. इत्युक्ते एकं प्रातिपदिकं स्वीकुर्मः, उदाहरणं धातुं स्वीकुर्मः, उदाहरणं स्पठ इति धातुं स्वीकुर्मः. तत्र सन् इति सनादिप्रत्ययस्य प्रयोगं कुर्मश्चेत् धातु प्लस सनादिप्रत्यय पुनरेकवारं धातोः निर्माणं भवति. सो यू कैन हैव पठ प्लस सन पि पठिष इति धातुः भवति. तत्र क्विप् इति कश्चन कृत् प्रत्ययः अस्ति, तस्य निर्माणं कुर्मश्चेत् पि पठिष प्लस कृत् प्रत्ययः क्विप्. तत्र पि पठिष इत्यत्र शकारः पूर्णः अस्ति, पि पठिष इत्यत्र अकारस्य लोपं कृत्वा पि पठिष इति कर्तुं शक्नुमः. अनन्तरं पि पठिष प्लस सु या पि पठिष पि पठिषौ पि पठिषा इति सर्वाणि सुबन्तरूपाणि कर्तुं शक्नुमः. सो यू कैन cycle around this chart as many times as you want. अन्ते तु नामपदे नो चेत् क्रियापदे एव विरमामहे. अन्ते विरामः तु केवलं नामपदे नो चेत् क्रियापदे एव भवति. अन्यद् उदाहरणं किं, वि प्लस नम इत्यत्र क्त इति कृत् प्रत्ययस्य प्रयोगं कुर्मश्चेत् वि प्लस नत इति प्रातिपदिकं सिद्ध्यति. तत्र आ इति स्त्री प्रत्ययं प्रयुज्मश्चेत् विनता इति पुनरेकवारं प्रातिपदिकस्य निर्माणं भवति. तत्र अण इति तद्धित् प्रत्ययं स्थापयामश्चेत् विनता प्लस अण वैनतेय इति पुनः एकवारं प्रातिपदिकस्य निर्माणं भवति. अनन्तरं सुप्रत्ययं स्वीकृत्य तत्र नामपदस्य निर्माणं कर्तुं शक्यते. अनेन प्रकारेण संस्कृतभाषायां भिन्नानि प्रत्ययानि योजयित्वा भिन्नानां शब्दानां निर्माणं भवितुम् अर्हति. एतत् सर्वं तु सर्वेषां प्रत्ययानां विषये संक्षेपरूपेण मया उक्तम्. अद्य अस्मिन् वर्गे वयं कृत् प्रत्ययानां विषये विस्तारेण पठामः. अतः कृत् प्रत्ययानां विषये किं दृष्टवन्तः, कृत् प्रत्ययाः धातुभ्यः आगच्छन्ति. कृत् प्रत्ययानां योजनेन प्रातिपदिकस्य निर्माणं भवति. अतः ये प्रत्ययाः धातुभ्यः आगच्छन्ति, येषां योजनेन प्रातिपदिकस्य निर्माणं भवति, ते सर्वे कृत् प्रत्ययाः. यथा गम इति धातुः अस्ति, क्त इति कृत् प्रत्ययः अस्ति, तेषां योजनेन गत इति प्रातिपदिकस्य निर्माणं भवति. धातु प्लस कृत् प्रत्ययः यत् प्रातिपदिकं सिद्ध्यति तस्य नाम कृदन्तं. कृत् यस्य अन्ते तत् कृदन्तम्. अनन्तरं कृदन्तं प्लस सुप् प्रत्ययः इज इक्वल टू नामपदम् इति वक्तुं शक्नुमः. अतः कृत् प्रत्ययानां योजनेन कृदन्तस्य निर्माणं भवति. अनन्तरं कृदन्तेभ्यः सुप्रत्ययः आगच्छन्ति, तेषां योजनेन नामपदस्य निर्माणं भवति. एतावत् यावत् संशयाः सन्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः. कृत् इति नाम किमर्थं तत् प्रायः अहं न जानामि. तस्य दृष्ट्वा वदामि. तत्र यथा सुप् इति प्रत्ययसंक्षेपः अस्ति, तादृश कृत् इति कोऽपि प्रत्ययसंक्षेपः नास्ति. किमर्थम् एतत् कृत् नाम आचार्येण दत्तमस्ति तद् दृष्ट्वा वदामि. अन्यः संशयः अस्ति चेत् वदतु. सुप्तिङ् एतत्तु तत्र प्रत्याहाररूपेण एव नामानि दत्तानि सन्ति एतादृशानि, परन्तु कृत् प्रत्ययस्य विषये तादृशं नास्ति. अस्तु, तर्हि अग्रे गच्छामः. कानिचन उदाहरणानि कृत् प्रत्ययानां बहूनि सन्ति. 150 कृत् प्रत्ययाः आहत्य सन्ति. 50-100 150 आहत्य कृत् अप्रोक्सिमेट्लि 150 कृत् प्रत्ययाः सन्ति. कानिचन उदाहरणानि मया अत्र पाठितानि दत्तानि सन्ति. क्त, केलिमर्, णुल्, तुमुन्. बहवः कृत् प्रत्ययाः पाणिनिना पाठिताः. केचन कृत् प्रत्ययाः तु अन्येषु वार्तिकेषु अपि दृश्यन्ते. ण्यत्, घुरज्, गिणुन् एते सर्वे भिन्नाः कृत् प्रत्ययाः सन्ति. अस्मिन् वर्गे तु सर्वेषां कृत् प्रत्ययानाम् अध्ययनं वयं न कुर्मः. मुख्यानां कृत् प्रत्ययानाम् अध्ययनं कुर्मः. अन्येषां केषाञ्चन कृत् प्रत्ययानां विषये संक्षेपेण पश्यामः. परन्तु तस्मात् पूर्वं सर्वेषां कृत् प्रत्ययानां विषये किञ्चित्
विशेषरूपेण यत्किमपि ज्ञातव्यमस्ति, प्रक्रिया कथं भवति, रूपाणि कथं सिद्ध्यति, ते सर्वे नियमाः तु सर्वेषां कृत्प्रत्ययानां विषये समाना एव सन्ति। तेषां सर्वप्रथमम् अध्ययनं कुर्मः। किमर्थम्? अनन्तरं गत्वा कोऽपि नूतनः प्रत्ययः दृश्यते चेत् तस्यापि रूपाणि कथं करणीयानि तस्य विषये किञ्चित् ज्ञानं भवितुं शक्यते। अतः अग्रे गत्वा कृत्प्रत्ययानां प्रथमं किञ्चित् विश्लेषणं कुर्मः। तस्मात् पूर्वम् एकः विशेषः ज्ञातव्यः। सर्वे कृत्प्रत्ययाः सर्वेभ्यः धातुभ्यः सर्वासु अवस्थासु वा न विधीयन्ते। अत्र स्मरन्तु, लकाराणां विषये किमस्ति? एकवारं लट् लकारम् अहं पठामि चेत् कमपि धातुं स्वीकृत्य तत्र पीतः अन्ति नो चेत् ते इते अन्ते लकारस्य प्रत्ययानां प्रयोगं कर्तुं शक्नुमः। Lakars, the let lakar, root lakar are applicable for all dhatus. Similarly, sup pratyayas, su, aujas and so on are applicable for all pratipadikas. Parantu krut pratyyanam vishe tatha nasti. Sarve krut pratyayaha sarvebhyah dhatubhyah sarvasu avasthasu va na vidhiyante. Kaha arthaha? एकं नूतनं कृत् प्रत्ययं पश्यामश्चेत् कमपि धातुं स्वीकृत्य तस्य कृत् प्रत्ययस्य योजनं कर्तुं वयं न अर्हामः। तत्र विशेषः नियमः अस्ति। यथा केचन कृत् प्रत्ययः तु सर्वेभ्यः धातुभ्यः विधीयन्ते, केचन केवलं विशिष्टेभ्यः एव धातुभ्यः विधीयन्ते। केचन कृत् प्रत्ययः केवलं वेदेषु दृश्यन्ते, केचन लोकेषु अपि प्रयुज्यन्ते। केचन कृत् प्रत्ययाः केवलं कर्मणि प्रयोगे भवितुमर्हन्ति, केचन अन्ये कर्तरी प्रयोगे भवितुमर्हन्ति। एतादृशानि केचन केवलं भूतकाले भवितुमर्हन्ति, केचन केवलं भविष्यत्काले भवितुमर्हन्ति, केचन केवलं सकर्मकेभ्यः धातुभ्यः भवितुमर्हन्ति, केचन अकर्मकेभ्यः धातुभ्यः भवितुमर्हन्ति। एतादृशं भिन्नासु अवस्थासु भिन्नेभ्यः धातुभ्यः एते सर्वे कृत् प्रत्ययाः विधीयन्ते। इदानीं कृत् प्रत्ययानां विषये किञ्चित् विश्लेषणं प्रक्रियायाः किञ्चित् ज्ञानं प्राप्नुमः। कृत् प्रत्ययस्य केषाञ्चन वर्णानां प्रयोगसमये लोपः भवति। यथा क्तवतु इति प्रत्ययः अस्ति, परन्तु गम धातुना सह तस्य प्रयोगं कृत्वा कुर्मश्चेत् गतवत् तत्र उकारस्य श्रवणं न भवति। अतः केषाञ्चन वर्णानां प्रयोगसमये श्रवणं न भवति। अन्यत् उदाहरणं किम्? अनीयर् इति प्रत्ययः अस्ति, परन्तु तस्य रूपं कुर्मश्चेत् पठनीयर् इति न भवति। पठनीय, लेखनीय, गमनीय इति भवति। तत्र रेफस्य लोपः भवति। एते सर्वे वर्णाः अनुबन्धाः इति नाम्ना उच्यन्ते। अतः कृत् प्रत्ययस्य येषां वर्णानां प्रयोगसमये इत्युक्ते प्रयोगात् पूर्वमेव लोपः भवति तेषां नाम अनुबन्धाः इति। अतः कमपि कृत् प्रत्ययं स्वीकुर्मश्चेत् अस्मिन् कृत् प्रत्यये कः वर्णः अनुबन्धः अस्ति तस्य विषये कथं जानीमः? बहु सरलाः नियमाः सन्ति। अन्तिमव्यञ्जनं सर्वत्र लुप्यते। यथा अनियर् इत्यत्र अन्तिमव्यञ्जनं रेफा अस्ति, तस्य लोपः भवति। शानच् इत्यत्र चकारस्य लोपः भवति। अणुवुल् इत्यत्र लकारस्य लोपः भवति। अतः कृत् प्रत्ययस्य अन्तिमव्यञ्जनं यत्किमपि अस्ति तस्य नाम अनुबन्धः, तस्य प्रयोगात् पूर्वं लोपः भवति। अन्यः नियमः अस्ति, प्रत्ययस्य आदौ यदि क वर्गीयः, च वर्गीयः, नो चेत् ट वर्गीयः वर्णः अस्ति, क ख ग घ ङ, स छ ज झ ञ, ट ठ ड ढ ण, एतेषु सर्वेषु वर्णेषु कोऽपि एकः वर्णः आदौ इत्युक्ते प्रथमस्थाने अस्ति, नो चेत् ल श ष एते त्रयः वर्णाः अस्ति। अतः आहत्य 18 अभवत्, 18 अभवत्। क वर्गीय 5, च वर्गीय 5, ट वर्गीय 5, 15, 16, 17, 18 लकार शकार षकार। एतादृशम् 18 वर्णेषु कोऽपि एकः वर्णः आदौ अस्ति तर्हि तस्य लोपः भवति। यथा क्त्वा आदौ ककारः अस्ति, तस्य लोपः भवति। शाकन् आदौ षकारः अस्ति, तस्य लोपः भवति। णवी आदौ णकारः अस्ति, ट ठ ड ढ ण, ट वर्गीय अस्ति, आदौ णकारः अस्ति, तस्य लोपः भवति। अनेन प्रकारेण कृत् प्रत्ययस्य आदौ स्थितानां
कवर्गीय चवर्गीय टवर्गीय वर्णानां नो चेत् लकार शकार शकाराणां सर्वदा प्रयोगात् पूर्वं लोपः भवति। तृतीयः नियमः अस्ति यत्र कुत्रापि अनुनासिकस्वरः अस्ति तस्यापि लोपः भवति। अनुनासिकस्वर इत्युक्ते स्वरस्य उपरि यत्र कुत्रापि चन्द्रबिन्दुः दृश्यते। वयं सामान्यरूपेण न लिखामः क्तवतु इति, केवलं क्तवतु इति लिखामः, परन्तु व्याकरणस्य पुस्तके तत्र क्तवतु इति एव लिखितं दृश्यते। अष्टाध्याय्यामपि तत्र क्तवतु इति एव लिखितमस्ति। तत्र तु इति सामान्य उकारः नास्ति, सानुनासिकः उकारः अस्ति। तत्र अनुनासिकम् अस्ति, अत्र तादृशस्य अनुनासिकस्य स्वरस्य अनुबन्धः इति संज्ञा भवति, तस्य लोपः भवति। क्तवतु इत्यत्र उकारः, शत्रु इत्यत्र ऋकारः, मनिन् इत्यत्र ईकारः, एतेषां सर्वेषां लोपः भवति। अतः किं ज्ञातव्यम्? अन्तिमव्यञ्जनस्य लोपः आदौ स्थितस्य क च ट वर्गीयवर्णस्य नो चेत् लकार शकार शकारस्य लोपः, तदा अनुनासिकस्वरस्य लोपः। अत्र पश्यतु, अनुनासिकस्वरः आदौ भवितुमर्हति, अन्ते भवितुमर्हति, मध्ये अपि भवितुमर्हति। The restriction whether it should be the last or the first is only in the first and the second rule. It is not there in the last rule. अनुनासिकस्वरः तु कुत्रापि भवितुमर्हति, अन्तिमव्यञ्जनं तु अन्ते एव भवेत्, तथा क वर्गीय च वर्गीय ट वर्गीय वर्णः नो चेत् लकार शकार शकाराः तु आदौ एव भवेयुः। उदाहरणानि पश्यामश्चेत् स्पष्टं भवेत्। शानच् इत्यत्र आदौ शकारः अस्ति, तस्य लोपः भवति, अन्ते चकारः अस्ति, तस्य लोपः भवति। अतः चकार शकारौ अत्र अनुबन्धौ। कमुल् इति कश्चन प्रत्ययः अस्ति, तत्र आदौ स्थितः ककारः, मध्ये स्थितः उकारः, अन्ते स्थितः लकारः, एतेषां सर्वेषां लोपः भवति। ङुवनिप् तत्र ड नास्ति, क ख ग घ ङ इति ङुवनिप् इति लिखितमस्ति। ङुवनिप् इत्यत्र आदौ स्थितः ङकारः, मध्ये स्थितः इकारः, अन्ते स्थितः पकारः, एतेषां सर्वेषां लोपः भवति। खिष्णुच् इति प्रत्ययं पश्यामश्चेत् आदौ स्थितः खकारः तथा अन्ते स्थितः चकारः, एतयोः लोपः भवति। अनन्तरं रु इति पश्यामश्चेत् तत्र किमपि नास्ति, अनुनासिकस्वरः अपि नास्ति, आदौ क वर्गीय च वर्गीय वर्णः अपि नास्ति, अन्ते व्यञ्जनमपि नास्ति, अतः अस्मिन् प्रत्यये कोऽपि अनुबन्धः नास्ति। So it is not necessary that there will be an anubandha in every possible pratyaya. There can be anubandha in some, most of them will have, परन्तु केचन प्रत्ययाः एतादृशाः अपि सन्ति येषु अनुबन्धाः न सन्ति। एतादृशं कृत्प्रत्ययं दृष्ट्वा तस्मिन् प्रत्यये के अनुबन्धाः सन्ति तेषां ज्ञानम् एतैः त्रिभिः नियमैः करणीयं, ज्ञातव्यं। तदनन्तरं तेषां लोपं कृत्वा एव अग्रे गन्तव्यम्। अत्र कुत्रापि प्रश्नः अस्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः। If you are watching this as a live stream, if you are not in the hangout, and if you have a question, you can ping Nivedita Bhagini or you can ping me, and I'll take the question. Yeah, how is this Anubandha related to Itsamnya? Itsamnya is Anubandha, tasya nama Itsamnya eva. Itsamnya and Anubandha are the names of one and the same thing. अन्यः प्रश्नः अस्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः। अस्तु, तर्हि कृत्प्रत्ययानां विषये किञ्चित् अन्यं विश्लेषणं कुर्मः। एकवारम् अनुबन्धलोपं करणीयः इति तु वयं जानीमः, अस्माभिः ज्ञातम्। इदानीम् अग्रे पश्यामः, अनुबन्धलोपात् अपि यत्किमपि अवशिष्यते तस्य कासुचन स्थितिषु कश्चन आदेशः भवितुम् अर्हति। अतः केषाञ्चन प्रत्ययानाम् अनुबन्धलोपात् परं कश्चन आदेशः भवितुम् अर्हति। तत्रापि केवलं त्रयः एव नियमाः सन्ति। यथा अनुबन्धलोपसमये अपि त्रयः एव नियमाः आसन्, अत्रापि त्रयः एव नियमाः सन्ति। यु इति अवशिष्यते चेत् तस्य
अन इति आदेशः भवति। कः अर्थः? कमपि प्रत्ययं स्वीकुर्मः, तत्र अनुबन्धलोपं कुर्मः, यदि यु इति अवशिष्यते, यकार प्लस उकार यु इति अवशिष्यते, तर्हि तस्य अन इति आदेशः भवति। यथा ल्युट् इति प्रत्ययं स्वीकुर्मः, तत्र लकारस्य इत्संज्ञा टकारस्य इत्संज्ञा इत्युक्ते अनुबन्धसंज्ञा, तेषां लोपं कृत्वा यु इति अवशिष्यते, तस्य अन इति आदेशः भवति। अतः गम प्लस ल्युट् इत्युक्ते गम प्लस यु इत्युक्ते गम प्लस अन इत्युक्ते गमन। अतः सर्वदा ल्युट् इज नॉट द ओनली प्रत्यय, wherever you get a u, liu is for example another pratyaya, wherever you get a u as an entity, after you delete all the anubandhas, you convert that u to ana. That's the first rule. तथैव वु इति अस्ति चेत् तस्य अक इति भवति। समानमेव, यत्र यु अस्ति तत्र अन भवति, यत्र वु अस्ति तत्र अक भवति। यथा वुल् इति कश्चन प्रत्ययः, तत्र णकारस्य टठ डढण इत्यनेन आदिस्थितस्य णकारस्य इत्संज्ञा, अन्तिम हल् अस्ति लकारः, तस्य इत्संज्ञा, लकार णकारौ अनुबन्धौ तेषां लोपः भवति, वु इति अवशिष्यते, तस्य अक इति आदेशः भवति। यथा गई प्लस णबुल, गई प्लस वु, गई प्लस अक यान्तवान्तादेशं कृत्वा गायक इति द्वितीयः नियमः। अतः प्रथमः नियमः यु इत्यस्य अन, द्वितीयः नियमः वु इत्यस्य अक, तृतीयः नियमः वि इति अवतिष्ठते चेत् तस्य केवलं लोपः भवति, वि इति एव अवशिष्यते चेत् तस्य लोपः भवति। यथा क्विप् इत्यत्र ककारस्य अनुबन्धसंज्ञा, पकारस्य अनुबन्धसंज्ञा, अतः क्विप् इत्यत्र पकार ककारौ अनुबन्धौ, तयोः लोपं कृत्वा वि इति अवशिष्यते। सो वेरेवर ओनली वि रिमेन्स इट कंप्लीटली गेट्स रिमूव्ड, तस्य संपूर्ण रूपेण लोपः भवति। यथा दिश इति धातुः अस्ति, दिश प्लस क्विप्, तत्र ककार पकारयोः लोपं कृत्वा दिश प्लस वि, विकारस्य संपूर्ण वि इत्यस्य संपूर्ण लोपं कृत्वा दिश। सो यू सी द सेम फॉर्म, परन्तु तत्र भेदः अस्ति। पूर्वं यः दिश आसीत् सः धातुः अस्ति, अनन्तरं यः दिश अस्ति सः तत्तु प्रातिपदिकम् अस्ति, अतः तस्य अग्रे रूपाणि दिग्दिशौ दिशः, दिशं दिशौ दिशः, एतादृशानि तस्य रूपाणि भवन्ति। अत्र अर्थपरिवर्तनम् अपि भवति, परन्तु तेषां विषये तस्य विषये अद्य विस्तारेण चर्चां न कुर्मः। दिश इत्युक्ते टु गिव एन ऑर्डर और टु गिव अ डायरेक्शन, in the same way you can say dish is direction. So from to give an order or to give an direction, you omit the part of the verb and you say it's dish is direction. So yatra yatra krut pratyanam योजनं भवति, तत्र तत्र अर्थपरिवर्तनं तु भवत्येव। येषां कृत् प्रत्ययानां विषये वयम् अद्य विस्तारेण पठामः, तेषां विषये किं किम् अर्थपरिवर्तनं भवति तदपि विस्तारेण पश्यामः। अत्र प्रश्नाः सन्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः। एकः प्रश्नः अस्ति। वदतु महोदय। क्विप् सर्वेभ्यः धातुभ्यः विधीयते? सर्वेभ्यः धातुभ्यः क्विप् इति विधीयते। क्विप् च इति तस्य सूत्रं, सर्वेभ्यः धातुभ्यः विधीयते। अस्तु, तद् सामान्यतया अहं जानामि कर्त्रर्थे भवति इति। कर्त्रर्थे, करोति इत्यस्मिन् अर्थे भवति। सः एव अर्थः, अन्य कोऽपि अर्थः नास्ति? सः एव अर्थः, प्रायः सर्वत्र सः एव अर्थः अस्ति। अस्तु अस्तु, धन्यवादः। अन्यः प्रश्नः अस्ति चेत् वदन्तु। हलो, श्रूयते? कृत् प्रत्ययाः सर्वेभ्यः धातुभ्यः न विधीयन्ते इति पूर्वमुक्तम्। आम्, सर्वे कृत् प्रत्ययाः, केचन कृत् प्रत्ययाः तु सर्वेभ्यः धातुभ्यः विधीयन्ते, केचन सर्वेभ्यः धातुभ्यः न विधीयन्ते। So what I'm saying is, just given a random krut pratyay, you cannot say that it gets applied to all or it doesn't get applied to all. There are all possible permutations and combinations that you can find out. अन्यः प्रश्नः अस्ति वा? अस्तु, तर्हि अग्रे गच्छामः। कृत् प्रत्ययानां प्रयोगविषये अग्रे
किञ्चित् पठित्वा अनन्तरं कृत्प्रत्ययानां विषये विस्तारेण पश्यामः। लकाराणां विषये वयं किं दृष्टवन्तः? लकाराणाम् उपस्थितौ लकाराणां प्रयोगसमये गणविकरणम् इति किञ्चित् आगच्छति। दशगणानां भिन्नानि विकरणानि सन्ति। प्रत्येकस्य गणस्य भिन्नं विकरणम् अस्ति। तिङ्प्रत्ययानां योजनं कुर्मश्चेत् तस्य विकरणस्य प्रयोगः करणीयः। कृत्प्रत्ययानां विषये किं ज्ञातव्यं? केषाञ्चन कृत्प्रत्ययानाम् उपस्थितौ गणविकरणस्य प्रयोगः भवति। So not all कृत्प्रत्ययास् require गणविकरण, but there are some कृत्प्रत्ययास् that will require गणविकरणम्। तत्र नियमः बहु सुलभः अस्ति। येषु कृत्प्रत्ययेषु शकारः अनुबन्धः अस्ति ते कृत्प्रत्ययः सर्वदा गणविकरणेन सह आगच्छति। एतादृशाः केवलं 9 कृत्प्रत्ययाः सन्ति। Out of all the कृत्प्रत्ययास that exist in the language, there are only 9 कृत्प्रत्ययास which have shakar as anubandha, and therefore there are only 9 कृत्प्रत्ययास which will come with the gana vikaranam. उदाहरणं शत्रु इति प्रत्ययं स्वीकुर्मश्चेत् तत्र शकारः अनुबन्धः अस्ति। वयं किं दृष्टवन्तः? प्रत्ययस्य आदौ कवर्गीय चवर्गीय टवर्गीय व्यञ्जनं नो चेत् लकार शकार शकार एतेषु कोऽपि अस्ति चेत् तस्य अनुबन्धसंज्ञा भवति। दैट शकार इज कमिंग ओवर हियर एंड इट इज तालव्य शकार, नॉट द मूर्धन्य शकार। इट इज नॉट द सेकंड श, इट इज ओनली द फर्स्ट श। सो केवलं शकारस्य एव यत्र यत्र शकारस्य इत्संज्ञा भवति, अनुबन्धसंज्ञा भवति, तत्र तत्र गणविकरणम् आगच्छति। यथा शत्रु प्रत्ययः, तत्र शकारः अनुबन्धः अस्ति, अतः नृत् अनेन धातुना सह शत्रु प्रत्ययः आगच्छति चेत् किं भवति? नृत् प्लस शत्रु। तत्र चतुर्थगणस्य नृत इति चतुर्थगणस्य धातुः, तत्र गणविकरणं यकारः नृत् प्लस य प्लस शत्रु नृत्यत्। अनेन प्रकारेण तत्र रूपं सिद्ध्यति। अन्यदुदाहरणं ज्ञा इति नवमगण क्रियादिगणस्य धातुः। ज्ञा प्लस शत्रु, नवमगणस्य विकरणं न इति, ज्ञा प्लस न प्लस शत्रु जानत्। अनेन प्रकारेण शत्रु भवतु, शानच् भवतु, नो चेत् शधै शधैन् एतादृशानि शध्यै, क्षम्यतां, शध्यै शध्यैन् एतादृशानि एतादृशा 9 प्रत्ययाः सन्ति येषां प्रयोगसमये शकारः अनुबन्धः दृश्यते, अतः गणविकरणस्य आगमनं भवति, गणविकरणं तत्र आगच्छति। येषु कृत्प्रत्ययेषु शकारः अनुबन्धः नास्ति तत्र तु गणविकरणं न आगच्छति। यथा क्त इति प्रत्ययं पश्यामः, तत्र शकारः नास्ति, शकारस्य अनुबन्धसंज्ञा नास्ति, अतः तत्र गणविकरणं न आगच्छति। नृत् प्लस त नृत्, ज्ञा प्लस त ज्ञात, तत्र यकारः नो चेत् नकारः न आगच्छति। अनेन प्रकारेण यत्र यत्र शकारः अनुबन्धसंज्ञां प्राप्नोति तत्र तत्र तेषु कृत्प्रत्ययानां प्रयोगेषु गणविकरणं दृश्यते। संशयः अस्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः। अस्तु, तर्हि अग्रे गच्छामः। कृत्प्रत्ययानां प्रयोगसमये अन्यः अपि एकः विशेषः ज्ञातव्यः। Probably the most important thing that you should never ever forget as far as the krut pratyayas are concerned, the concept of idagam. If you have not heard it before, I'm going to explain it in thorough details. If you have heard it before, it may be a revision for you. So krut pratyayaha dvedha santi. So all the krut pratyayas are classified into 2 classes, set and anit. इदानीं केवलम् एतत् स्मरन्तु यत् set is one group, anit is other group. I will explain what set and anit is and why is this kind of classification done. I will explain that, but for now just understand that it is classified into 2 groups, set तथा anit. अतः कृत् प्रत्ययानां प्रकारद्वयं set तथा anit. There are total 17 set प्रत्ययाः. Set प्रत्ययाः आहत्य 17 सन्ति।
तत्र केचन सेट् प्रत्ययाः मया लिखिताः, 9 सेट् प्रत्ययाः तत्र मया लिखिताः सन्ति। क्त, क्तवतु, क्त्वा, तुमुन्, तव्य, तव्यत्, त्रिच्, तृन् तथा क्वसु. So there are 9 most important krut pratyaya which are set, which are written on the screen over there. आहत्य तु 17 सन्ति, मया तत्र प्रारम्भे 9 मुख्याः सेट् प्रत्ययाः तत्र लिखिताः सन्ति। अन्ये 8 सेट् प्रत्ययाः ये सन्ति ते केवलं वेदेषु दृश्यन्ते. So there are remaining 8 set pratyayas, but they are not used in laukika sanskritam. केवलं तेषां प्रयोगः वैदिक संस्कृते दृश्यते, अतः तेषां प्रायः तादृशं महत्त्वं नास्ति यादृशम् अन्येषां 9 प्रत्ययानाम् अस्ति. अन्ये सेट् प्रत्ययाः 8, अन्ये 8 सेट् प्रत्ययाः केवलं वेदेषु दृश्यन्ते. तवै, तवैन्, तोसुन्, त्वन्, तवेङ्, क्से, से, सेन्, क्वसु. एते 8 अत्रापि 9 अभवत्, 1 2 3. अस्तु, अत्र 9 क्वसु इति नास्ति, तत्र दोषः अस्ति. अन्ते क्वसु इति मा भूत्. केवलं तवै, तवैन्, तोसुन्, त्वान्, तवेङ्, क्से, से, सेन्. एते 8 प्रत्ययाः केवलं वेदेषु दृश्यन्ते. अन्ये 9 प्रत्ययाः तु लौकिक संस्कृते अपि दृश्यन्ते. So the second line, the क्वसु, it's a typing mistake. I'll change it later on. एते 17 कृत् प्रत्ययाः सेट् कृत् प्रत्ययाः सन्ति. अन्ये सर्वे कृत् प्रत्ययाः अनिट् सन्ति. So the कृत् pratyayas are divided into 2 classes, set and anit. The only set pratyayas are 17 which are shown on the screen. Out of them 9 are most important because they are actually used in the prayoga. Remaining 8 are only in the Vedas. Rest all pratyayas are anit set, are anit कृत् प्रत्ययाः. अग्रे पश्यामः, धातवः अपि त्रिविधाः सन्ति. So the dhatus are also classified into 3 types: set, tatha anit, tatha wait. Again, I will tell the meanings of all 3 classes, but at this moment just understand that krut pratyayas are classified into 2 types, set and anit. Similarly, dhatus are classified into 3 types, set, anit and wait. धातु पाठम् उद्घाटयामश्चेत् तत्र प्रत्येकस्य धातोः यत् वर्णनम् अस्ति तत्र सः धातुः सेट् अस्ति, नो चेत् अनिट् अस्ति, नो चेत् वेट् अस्ति इति लिखितम् अस्ति. So krut pratyayas, it's very simple. There are only 17 set and remaining anit. So you can write it on the slide here. Dhatunam vishe tadrusham nasti. There are lot number of set, some more anit and some wait. So we cannot show it on the screen. परन्तु उदाहरणं पश्यामः. पठ इति धातुं स्वीकुर्मः. धातुपाठम् उद्घाटयामश्चेत् किं दृश्यते? पठव्यक्तायां वाचि भ्वादि सकर्मकः सेट् परस्मैपदी. तत्र प्रत्येकं धातुं पश्यामश्चेत् तत्र सेट् अस्ति, नो चेत् अनिट् अस्ति, नो चेत् वेट् अस्ति इति लिखितम् अस्ति. गम इति धातु अस्ति, सः अनिट् अस्ति. मुह इति धातु अस्ति, सः वेट् अस्ति. अतः बहवः धातवः सेट् सन्ति, केचन धातवः अनिट् सन्ति, अन्येपि केचन वेट् सन्ति. So if you look at the number of set dhatus is maximum, then number of anit dhatus, and number of weight dhatus is like 50 or so. I don't remember the number, but sometimes 47 or 50 is the number of weight dhatus. Anits are also like, I think, in the order of hundreds. Total number of dhatus, dhatunam sampurnarupena sankhya asti 2000. So 50 odd are weight, some 100, 200 I think are anit, and most of them are set. So 80-85% dhatus are all set. There are some anit and very little number of weight. अतः किं ज्ञातव्यं? प्रत्ययानां कृत् प्रत्ययानां प्रकारद्वयं, सेट् तथा अनिट्. धातूनां प्रकारत्रयं, सेट् तथा अनिट् तथा वेट्. Now I'll tell you why this kind of classification is done and what is the meaning of all these classes. But before that, यदि अत्र संशयः अस्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः. तर्हि पश्यन्तु, अग्रे गच्छामः.
कृत् प्रत्ययानां प्रयोगसमये एकः विशेषः ज्ञातव्यः. Whenever you are applying krut pratyaya to a dhatu, there is something very important that you have to understand. सेट् धातोः यदि सेट् प्रत्ययः भवति तर्हि धातु प्रत्यययोः मध्ये कश्चन इकारः आगच्छति. अयम् इडागमः नाम्ना ज्ञायते. So if you pick up a set dhatu and if you pick up a set krut pratyaya, then an ikar will come in between them. Tasya naam idagamaha. Udharanam pashyamah. Path iti set dhatu asti. Tavyat iti set pratyayah asti. Ubhayoho yojanam kurmashchet path plus tavyat ityatra madhye ikarah agacchati. Path plus e plus tavyat pathitavya. So you will always see an ikara whenever on the left hand side there is a set dhatu and on the right hand side there is a set pratyaya. Please understand, both the dhatu and the pratyaya must be set for idagama. Yadyapi tayoho ekah api anit asti tarhi idagamah na bhavati. Yadi dhatuh anit asti नो चेत् प्रत्ययः अनिट् अस्ति तर्हि इडागमः न भवति. यथा पठ इति सेट् धातु अस्ति परन्तु अनियर् इति अनिट् प्रत्ययः अस्ति तत्र इडागमः न भवति. पठनीय इति रूपं भवति. गम इति अनिट् धातु अस्ति तव्यत् इति सेट् प्रत्ययः अस्ति तत्रापि इडागमः न भवति. गन्तव्य इति रूपं सिद्ध्यति. So for the idagama to exist, both the dhatu and the pratyaya must be set. And on the previous slide, we have thoroughly understood what is set and what is anit. And the purpose of classifying the dhatus and the pratyayas in set and anit is exactly this. Yadi dhatuhu api set, pratyaya api set, tarhi ubhayoho madhye ikarasya agamah bhavati, tasya nama idagamah. यदि धातुः नो चेत् प्रत्ययः अनिट् अस्ति तर्हि इडागमः न भवति. And wait is effectively va plus it. So the dhatu is it optionally. अतः तत्र इडागमः अपि optionally भवति. Wait धातोः इडागमः विकल्पेन भवति. So wait means va plus it means that dhatu can act as it as well as anit. So whenever that dhatu acts as it, if there is an it pratyaya, it will do an idagama. Whenever that dhatu acts as anit, it will not do an idagama. अतः वेट धातोः इडागमः विकल्पेन भवति. अतः पोष्ठकरूपेण किं वक्तुं शक्नुमः? If there is a set combination of set pratyay and set dhatu, तत्र इडागमः भवति. यदि अनिट धातुः नो चेत् अनिट प्रत्ययः अस्ति तर्हि इडागमः न भवति. So anit plus set, anit plus anit and set plus anit कुत्रापि इडागमः न भवति. Anit plus wait इत्यत्रापि इडागमः न भवति. परन्तु set plus wait or wait plus set to be precise of the order, wait धातु अस्ति, set प्रत्यय अस्ति, तत्र विकल्पेन इडागमः भवति. अतः कृत् प्रत्ययानां प्रयोगसमये सर्वदा इडागमः भवति वा न भवति तत् ज्ञात्वा एव तस्य निश्चयं कृत्वा एव अग्रे रूपसिद्धिः करणीया. अतः मूलरूपेण वयं किं किं दृष्टवन्तः? कमपि नूतनं प्रत्ययं स्वीकुर्मश्चेत् फर्स्ट गेट rid of the अनुबन्धानां लोपः. अनन्तरम् आदेशः अस्ति चेत् करणीयः. यु इत्यस्य वु इत्यस्य यु इत्यस्य अन वु इत्यस्य अक नो चेत् वि इत्यस्य तु लोपः एव भवति. तदनन्तरं शकारः इत्संज्ञकः अस्ति चेत् तत्र गणविकरणम् आगच्छति. तदनन्तरं यदि धातुः इट् तथा प्रत्ययः इट् अस्ति चेत् तत्र इडागमः आगच्छति. So these are the four important points that you should understand wherever you want to take up any krut pratyaya and apply it. So all these four things that I have taught are applicable to all 150 krut pratyaya. Adya kevalam
पञ्चदश वा पञ्चदश कृत्प्रत्ययानां विषये अध्ययनं कुर्मः, परन्तु एते सर्वे नियमाः तु सर्वेषां कृत्प्रत्ययानां कृते अपि प्रयोक्तुं शक्नुमः इति ज्ञातव्यम्। संशयाः सन्ति चेत् वदन्तु, नो चेत् दिस् इस् अ वेरी इम्पोर्टेण्ट् कन्सेप्ट् आफ् इडागम। हा, वदतु महोदय। विकल्पेन इति उक्तम्। अत्र विकल्पः इत्यत्र नियमाः सन्ति वा, कथं विकल्पः करणीयः? न, विकल्प इत्युक्ते वक्तुः इच्छा एव, विवक्षा एव, विवक्षानुगुणमेव, सम्पूर्णरूपेण विवक्षा एव। अस्तु अस्तु अस्तु। अन्यः प्रश्नः अस्ति चेत् वदन्तु। सो दिस् इस् प्रोबेबली द मोस्ट इम्पोर्टेण्ट् पार्ट् आफ् कृदन्त, कन्सेप्ट् आफ् कृदन्त। यदि इडागमनिर्णयस्य विषये सम्यक् रूपेण ज्ञानं भवति तर्हि कृत् प्रत्ययन विषये किमपि काठिन्यं न भासते। यदि इडागमनिर्णयस्य विषये प्रश्नाः सन्ति तर्हि कृत् प्रत्ययानाम् अध्ययनं सम्यक् रूपेण न भवितुम् अर्हति। So please take a minute to understand, to look at this chart and understand how the idagama happens. There are only 17 set pratyayas, out of which only 9 really matter because remaining 8 are only applicable in Vedas. And for dhatus, you open your Dhatu Rupa Nandini kamapi pustakam udghatya tatra pratyekasya dhatoh agre likhitamasti, set asti, nochet anit asti, tatra likhitamasti. Tad drishtva idagamस्य निर्णयः करणीयः। अस्तु, संशयाः न सन्ति चेत् अग्रे गच्छामः। कृदन्त शब्दानां वाक्ये प्रयोगं कथं, कस्मिन् अर्थे वयं कर्तुं शक्नुमः? तत्र प्रायः कृदन्तानां 4 प्रयोजनानि दृश्यन्ते। So कृदन्तास् are applied in 4 different contexts. चतुर्विध तस्य प्रयोजनानि, चतुर्विधानि प्रयोजनानि सन्ति। प्रथममस्ति नामरूपेण। पाचकः ओदनम् अपचत्वा, तत्र पच धातोः णुगुल् प्रत्ययान्तरूपमस्ति पाचक। सो इट्स् अ नेम् ऑफ अ पर्सन। पाचकः ओदनम् अपचत्वा, डेसिग्नेशन और नेम। किं त्वं मार्जनम् अकुरुः, तत्र मृज धातोः लृट् ल्युट् प्रत्ययः अस्ति मार्जनम्। अतः पाचकः ओदनम् अपचत्वा किं त्वं मार्जनम् अकुरुः इत्यत्र सर्वत्र कृत् प्रत्ययानां नामरूपेण प्रयोगः कृतः दृश्यते। कृत् प्रत्ययान्त शब्दानां विशेषणरूपेण अपि प्रयोगः भवति। यथा गच्छन्तं रामम् अहं पश्यामि। राम इति नामपदं, गच्छन्तम् इति तस्य विशेषणं। रामः गच्छन् अस्ति, तम् अहं पश्यामि। मिलित्वा किं भवति? गच्छन्तं रामम् अहं पश्यामि। तत्र शत्रुप्रत्ययस्य प्रयोगः कृतः अस्ति। नो चेत् पानीयं दुग्धम् अहम् अपिबम्। पानीयं, द वन विच इज वर्थ ड्रिंकिंग। पानीयं दुग्धम् अहम् अपिबम्। तत्र अनीयर प्रत्ययस्य दुग्धम् इति विशेष्यं, पानीयम् इति विशेषणम्। कृत् प्रत्ययानां प्रयोगः अव्ययरूपेण अपि भवितुम् अर्हति। पाठं पठित्वा सः क्रीडति। तत्र क्त्वा प्रत्ययान्तरूपमस्ति पठित्वा। Please understand, this might not be something that you all know, but avyayas are also प्रातिपदिक्स्। प्रातिपदिकेभ्यः एव तत्र सुप्रत्ययस्य प्रयोगं कृत्वा सुप्रत्ययस्य अग्रे लोपं कृत्वा अव्ययानां निर्माणं भवति। अतः अव्ययाः अपि प्रातिपदिकानि, मूलरूपेण प्रातिपदिकानि एव सन्ति। अनन्तरं they get converted to तस्य अव्ययेषु तस्य परिवर्तनं भवति। अतः पाठं पठित्वा सः क्रीडति, तत्र पठित्वा इति अव्ययरूपेण कृत्प्रत्ययस्य कृदन्तस्य प्रयोगः कृतः दृश्यते। युद्धं जेतुं शस्त्राणि नयामि। तत्रापि तुमन् प्रत्ययान्तशब्दस्य प्रयोगः अव्ययरूपेण कृतः दृश्यते। सो द मोस्ट 3 कॉमन थिंग्स, नामरूपेण, विशेषणरूपेण, नो चेत् अव्ययरूपेण। चतुर्थं प्रयोजनमस्ति क्रियारूपेण। रामः वनं गतवान् इत्यस्मिन् वाक्ये गतवान् अस्य शब्दस्य क्रिया इत्यस्मिन् अर्थे प्रयोगः कृतः दृश्यते। परन्तु अत्र किं स्मर्तव्यं? गतवान् इति क्रियापदं नास्ति। सो इट इज नॉट अ क्रियापद। व्हाई? बिकॉज अ क्रियापद is always generated by a
विकरण प्लस तिङ् प्रत्यय, तत् कोष्टकं स्मरन्तु, प्रथम फर्स्ट स्लाइड मध्ये एव अहं दर्शितवान्, तत्र किमस्ति, धातु प्लस विकरण प्लस तिङ् प्रत्यय इज इक्वल टू क्रियापदम्, तेन प्रकारेण एव क्रियापदस्य निर्माणं भवति। अत्र तु एषः कृत् प्रत्ययान्त शब्दः अस्ति। कृत् प्रत्ययान्त शब्दास् आर ऑलवेज नामपदास् बिकॉज दे आर जनरेटेड फ्रॉम प्रातिपदिकास्, दे आर नॉट क्रियापदास्। अतः अत्र किमस्ति, क्रिया इत्यस्मिन् अर्थे अस्य शब्दस्य प्रयोगः कृतः अस्ति, परन्तु एतत् क्रियापदं नास्ति। अतः सम्पूर्णं वाक्यं वदामश्चेत् रामः वनं गतवान् अस्ति इति वक्तुं शक्नुमः, नो चेत् रामः वनं गतवान् आसीत् इति अपि वक्तुं शक्नुमः। अतः अस्ति नो चेत् आसीत् इत्यस्य अध्याहारं कृत्वा सम्पूर्णं वाक्यं वक्तुं शक्नुमः, परन्तु मूलरूपेण क्रियायाः अर्थः तु गतवान् इत्यनेन एव दृश्यते, प्राप्यते। अतः रामः वनं गतवान् इत्यत्र गतवान् इति क्तवतु प्रत्ययान्त नामपदं क्रियायाः अर्थं दर्शयति। तथैव मया पाठः पठितव्यः, मया पाठः पठितव्यः अस्ति इति सम्पूर्णं वाक्यं, परन्तु क्रियायाः अर्थः तु पठितव्यः इत्यनेनैव दर्श्यते। अतः मया पाठः पठितव्यः इत्यत्र तव्यत् प्रत्ययान्त शब्दः, अयं कृदन्त शब्दः क्रियायाः अर्थं दर्शयति। अतः कृदन्तानां चत्वारि प्रयोजनानि सन्ति, नाम, विशेषणम्, अव्ययम् तथा क्रिया। But as far as kriya is concerned, you should understand that it is not kriya pada, it is a nama pada that indicates a kriya. संशयः अस्ति चेत् वदतु, नो चेत् अग्रे गच्छामः। So this all is background of whatever we wanted to study for all krut pratyas. अग्रे पश्यामः, अस्मिन् वर्गे किं पठामः। संस्कृतभाषायां ये प्रत्ययाः प्रामुख्येन उपयुक्ताः दृश्यन्ते ते सर्व अद्य विस्तारेण पठिष्यन्ते। अतः णबुल्, तृच्, तव्यत्, अनियर् एते सर्वे 12 प्रत्ययाः मया निर्दिष्टाः सन्ति। तत्रापि शत्रु शानच्, देयर इज ओनली रिटन 2 शत्रु एंड शानच्, तत्र भविष्यत् शत्रु, भविष्यत् शानच्, कर्मणि शानच् एते सर्वे भिन्नाः भिन्नाः भेदाः सन्ति। तेषां विषये अद्य विस्तारेण अध्ययनं कुर्मः। अतः एतेषां सर्वे, अद्य इत्युक्ते अद्य नो चेत् श्वः, एतेषां सर्वेषां प्रत्ययानां विषये अस्मिन् वर्गे विस्तारेण अध्ययनं कुर्मः। तदनन्तरम् अन्यान् अपि कांश्चन प्रत्ययान् संक्षेपेण पठामः। एते सर्वे प्रत्ययाः तु विस्तारेण पठ्यन्ते, अन्ये केचन प्रत्ययाः संक्षेपेण अस्माभिः दृश्यन्ते। We cannot cover all 150, it is out of scope, and most of them you will see only applicable for limited number of dhatus. But whatever pratyayas are widely used, I am going to cover all or most of them in this class. So this was all पीठिका, एता तु सर्वा पीठिका आसीत्। इदानीम् अग्रे गत्वा प्रत्येकं प्रत्ययं णुबुल्, नो चेत् तृच्, नो चेत् तव्यत्, so we'll pick up each pratyay one by one and we will talk in details about all these pratyayas. Whatever we have spoken so far is applicable for all 150 pratyayas. Whatever we are going to talk after this is going to be applicable for that individual pratyaya. अतः सर्वेषां प्रत्ययानां विषये या कापि पीठिका अस्ति तस्य वयम् अध्ययनं कृतवन्तः। तत्र कुत्रापि संशयः अस्ति चेत् वदन्तु, नो चेत् एकम् एकं प्रत्ययं स्वीकृत्य तस्य डिसेक्शन इति विस्तारेण अध्ययनं कुर्मः। अस्तु, तर्हि अनेनैव क्रमेण गच्छामः। सर्वप्रथम णुबुल् इति प्रत्ययं स्वीकुर्मः। क्रियायाः कर्ता इत्यस्मिन् अर्थे सर्वेभ्यः धातुभ्यः णुबुल् इति प्रत्ययः भवति। सो द वन हू डज द एक्शन, क्रियायाः कर्ता, अस्मिन् अर्थे सर्वेभ्यः धातुभ्यः णुबुल् प्रत्ययः भवति। अत्र णकारस्य अनुबन्धसंज्ञा, लकारस्य अनुबन्धसंज्ञा वु इति अवशिष्यते, तस्य अक इति आदेशः भवति। अतः वु इज कन्वर्टेड टू अक। रूपनिर्मितेः सामान्य नियमः कः?
धातोः णिच् प्रत्ययान्तरूपं कुर्मः, तदनन्तरं णिच् प्रत्ययान्तरूपस्य अन्ते यति नो चेत् यते आगच्छति किल, तस्य स्थाने क इति स्थापयामश्चेत् ण्वुल् प्रत्ययान्तरूपं सिद्ध्यति। यथा लिख, तत्र णिच् प्रत्ययान्तरूपं किं भवति? लेखयति नो चेत् लेखयते। तत्र यति नो चेत् यते इत्यस्य स्थाने ककारं स्थापयामश्चेत् लिखति, सः लेखकः। So it is very easy to create a णुल् pratyayanta form. We typically know the णिच् pratyayanta form. That's probably more closer to our hearts. We have been using it more often than णुल्. So णिच् pratyayanta रूपं कृत्वा तत्र यति नो चेत् यते यत् किमपि आगच्छति तस्य स्थाने ककारं स्थापयामश्चेत् णुल् प्रत्ययान्त शब्दस्य रूपं सिद्ध्यति। एतत्तु पुल्लिङ्गे। स्त्रीलिङ्गे किं भवति? पुल्लिङ्गरूपं प्रथमं कृत्वा अनन्तरम् अक इत्यस्य स्थाने इका इति स्थापयामश्चेत् स्त्रीलिङ्गरूपमपि सिद्ध्यति। यथा लेखक, तत्र अक इति अस्ति, तस्य स्थाने इका इति स्थापयामश्चेत् लेखिका। अतः लिखति सः लेखकः, लिखति सा लेखिका। सो णुल् प्रत्ययान्त शब्द रूपस्य अर्थः अस्ति क्रियायाः कर्ता। That's what we said. लिखति, the one who does the action of writing. लिखति सः लेखकः नो चेत् लिखति सा लेखिका। पुल्लिङ्गे बाल शब्दवत्, स्त्रीलिङ्गे माला शब्दवत्, नपुंसकलिङ्गे फल शब्दवत् एतेषां रूपाणि भवन्ति। कानिचन उदाहरणानि। सो चल, तस्य णिच् प्रत्ययान्तरूपमस्ति चालयति। यति इत्यस्य स्थाने ककारं स्थापयामश्चेत् चालक। So the one who walks is called chalaka. Typically in our Hindi and other languages, the one who drives is called chalaka. तदपि चालक एव भवति संस्कृतभाषायां, परन्तु किमर्थं चालय इत्यस्यापि णिच् प्रत्ययान्तरूपं चालय, तत्रापि यकारस्य स्थाने ककारं स्थापयामश्चेत् चालक। परन्तु चल, the one who walks is also called चालक इति अत्र दृश्यते। ज्ञा, ज्ञापयति, ज्ञापक। ब्रू, वाचयति, वाचक। दृश, दर्शयति, दर्शक। तृ, तारयति, तारक। पठ, पाठयति, पाठक। छिद, छेदयति, छेदक। नी, नाययति, नायक। लिख, लेखयति, लेखक। कृ, कारयति, कारक। नृत, नर्तयति, नर्तक। सो if I am talking, अहम् अत्र णिच् प्रत्ययान्तरूपं वदामि, परन्तु क्रियायाः कर्ता इत्यस्मिन् अर्थे the one who dances is called नर्तक or the one who writes is called लेखक। केवलं रूपनिर्मिति कर्तुं णिच् प्रत्ययान्तस्य प्रयोगः करणीयः, अर्थसिद्ध्यर्थं णिच् प्रत्ययान्तस्य प्रयोगः न भवति। सो श्रु, the one who listens, श्रावक। तत्र केचन अपवादाः सन्ति। very little number of exceptions are there. दा, तत्र णिच् प्रत्ययान्तरूपं कुर्मश्चेत् दापयति पुगागमः भवति, परन्तु णुल् प्रत्ययान्तरूपं कुर्मश्चेत् न भवति, दायक। तथैव गै, गापयति, गायक। So these are the two common exceptions. There are probably handful of 5 or 10 of them. You can see them in the book. But like 99.9% cases मध्ये णिच् प्रत्ययान्तरूपं कृत्वा अनन्तरं यति इत्यस्य स्थाने ककारं स्थापयामश्चेत् पुल्लिङ्गरूपं भवति, अनन्तरम् इका इति स्थापयामश्चेत् स्त्रीलिङ्गरूपं भवति। सो चालिका, ज्ञापिका, वाचिका एतादृशानि सर्वाणि स्त्रीलिङ्गरूपाणि भवन्ति। एतत् सर्वं णुल् प्रत्ययस्य विषये अस्ति। अत्र संशयः अस्ति चेत् वदन्तु, नो चेत्। यः पठति सः पाठकः, सः पाठकः। यः पाठयति सः अपि पाठकः एव। पाठकः। किमर्थं? तत्रापि पाठय इत्यस्यापि णिच् पाठय एव भवति, तत्रापि यकारस्य लोपं कृत्वा पाठक। अतः सर्वेषां धातूनां सामान्यधातूनां णुल् एकं रूपम् अस्ति चेत् तस्य एव धातोः णिजन्त धातुरूपस्यापि णुल् समानरूपम् रूपेण तदैव भवति। अस्तु, रूप समाने एव रूपे भवतः तत्र। अस्तु। महोदय, वदतु। ब्रू इति वदति इति अर्थः अस्ति। अत्र वाचकः
इत्युक्ते वदति इत्येव। हिन्दीभाषायां तु अन्यः अर्थः अस्ति, द वन् हू रीड्, तत्र पाठकः। सो पाठकः इत्युक्ते द वन् हू रीड्स्, वाचकः इत्युक्ते द वन् हू स्पीक्स्। अस्तु, one who reads or one who studies, पाठक। अन्यः प्रश्नः अस्ति चेत् वदतु। अतः प्रायः एतेषां केषाञ्चन शब्दानां हिन्दीभाषायाम् अर्थः अस्ति, संस्कृतभाषायाम् अर्थः भिन्नः। अत्र निच् प्रत्ययस्य योजनम् अनिवार्यं वा सर्वथा? न, योजनं न करणीयं, तत्र केवलं रूपसिद्ध्यर्थं कथं रूपं सिद्ध्यति, मूलरूपेण आचार्येण या प्रक्रिया उक्ता अस्ति तत्र तु निच् प्रत्ययं योजयतु इति न उक्तमस्ति। If you want to quickly do a णुवुल् प्रत्ययान्त form, you can do a niche pratyanta form and then get rid of yati or yati and put a ka. Is all that I am saying. न स्पष्टं वा? प्रश्नः अस्ति वा? निच् अन्तरा कर्तुं न शक्यते वा इति प्रश्नः। कः प्रश्नः? निच् विना। निच् प्रत्ययं विना एव भवति, मूलप्रक्रियायां तु निच् प्रत्ययं विना एव भवति, परन्तु तस्य विषये ये के सर्वे नियमाः सन्ति तेषाम् अत्र विस्तारेण उल्लेखः मा भूत्। अतः अहम् उक्तवान् सामान्यरूपेण किं करणीयं, you do this is a shortcut that I have taught. You just do a niche pratyanta form and then get rid of niche the yati and put a ka. Niche इत्यस्य एव उदाहरणं मया किमर्थं स्वीकृतं, निच् इति सामान्यरूपेण सर्वैः व्याकरणस्य प्रारम्भिकस्तरीयकक्षायामपि ज्ञायते। So niche is taught in the beginner classes also, so almost everybody knows niche. अतः निच् प्रत्ययान्त रूपं कुर्मः चेत् immediately णुवुल् is direct, it's accessible is what I am saying. नो चेत् तत्र नियमाः सन्ति, यथा वृद्धिः करणीयः इति सर्व नियमः अस्ति, परन्तु तस्य विषये अत्र चर्चा मास्तु। So the point that I am trying to make is that whatever rules are there for making a णुवुल् प्रत्ययान्त रूपam, most of them or all of them are also used in doing the niche pratyayanta roopam, and rich is probably more easy to understand because you have been studying it for quite more time than wool. So you do a niche form in your mind and then you can just do a convert the yati to ka. अवगतं महोदय। अस्तु। अत्र नपुंसकलिङ्गं कथं भवति? चालकः, चालकं, चालकम् एव अस्तु, तदेव। अन्यः अस्ति वा संशयः? अग्रे गच्छामः। एतत् सर्वं तु णुवुल् प्रत्यय. So we have studied णुवुल् प्रत्यय thoroughly well. Given any random verb, you should be able to apply णुवुल् प्रत्यय on your own. अग्रे गच्छामः। तृच् इति अन्यः प्रत्ययः तस्मिन्नेव अर्थे भवति. सो एकस्मिन् णुवुल् तृचौ इति एकमेव सूत्रमस्ति, यत्र आचार्यः णुवुल् अपि वदति, तृच् अपि वदति। अतः क्रियायाः कर्ता अस्मिन् अर्थे सर्वेभ्यः धातुभ्यः तृच् प्रत्ययः भवति। पूर्वं वयं किं दृष्टवन्तः? क्रियायाः कर्ता अस्मिन् अर्थे सर्वेभ्यः धातुभ्यः णुवुल् प्रत्ययः भवति। अत्रापि तदैव क्रियायाः कर्ता अस्मिन् अर्थे सर्वेभ्यः धातुभ्यः तृच् प्रत्ययः भवति। So ta is not an anubandha because ka varga, cha varga and ta varga, these are the only anubandhas. Ta varga and pa varga are not the anubandhas. So ta is not an anubandha here. Chakarasya tu anubandha samnya bhavati. Atha tru iti avashishyate. Asya pratyasya vishaye kim smartavyam? Trich iti set pratyaya asti. So णुवुल् was not set, so we did not talk about it. But trich iti set pratyaya asti. The list of 9 pratyayas that I gave long back, it had truch in it. So truch is a set pratyaya. Atraha set dhatushu idagamah bhavati. Patha plus trich, tatra ikaraha agacchati. Patha iti set dhatuhu. Atha ikaraha agacchati. Pathetru. Anit dhatu asti chet ikaraha na agacchati. Da plus trich datru. Anena prakarena tasya rupam bhavati. Again, I am going to give a small trick of how to create a trich pratyayanta roopam.
To remember, the point to remember is that there are separate rules for creating Trich Pratyayanta Rupam. But and this trick is not what Acharya gives. Acharya will give the actual rules, but you don't need to know all the rules. If you listen to this trick and if you understand this trick, you will be easily able to create Trich Pratyayanta forms on your own. अतः प्रक्रियायाः नो चेत् रूपनिर्मितेः सामान्य नियमः कः? प्रथमं तुमुन् प्रत्ययान्त रूपं करोतु. So tumun is probably easier to understand. We have been studying it for many years probably. So tumun प्रत्ययान्त रूपं कृत्वा इत्यस्य स्थाने ऋ इति स्थापयामः. लिख लेखितुं तत्र इत्यस्य स्थाने ऋ इति स्थापयामश्चेत् लेखितृ. So all the forms like all the rules of idagam and all that are already there in tumun. You don't have to do anything new. So all that you do is you apply a tumun form and you get rid of that last So you keep ta because trich will also have a ta. You get rid of and you add a r there to create the trich pratyayanta form. As far as the rules of Ashtadhyayi are concerned, the prakriya for tumun and truch are identical, and therefore you can use one of them to create other. So if you think trich is more easy, you can create a trich form and then convert it back to tumun. But typically tumun is easy. We have been studying it from probably first paper of Gita Sopanam or equivalent exam. So prathamam tumun pratyayanta rupam krutva anantaram ityasya sthane ru iti sthapayamaschet Trich pratyayanta rupam siddhyati. So likha lekhitum lekhitru artha saha tadeva lekhati saha lekhita. Purvam vayam kim drishtavantah likhati saha lekhakah idanim tadeva likhati saha lekhita. Strilinge kim bhavati? Pullinga rupam krutva r ityasya sthane ri iti sthapayamah. Likh lekhitru तत्र रु इत्यस्य स्थाने रि इति स्थापयामश्चेत् लेखित्री. लिखति सा लेखित्री. पुल्लिंगे कर्तृ शब्दवत् कर्ता कर्तारौ कर्तारः तथैव लेखिता लेखितारौ लेखितारः. स्त्रीलिंगे नदी शब्दवत् नपुंसकलिंगे धातृ धातृ धातॄणि धातॄणि एतादृशानि रूपाणि भवन्ति. कानिचन उदाहरणानि पश्यामः. नी प्लस त्रिच नेतुम् अतः नेतृ. रूपाणि नेता नेतारौ नेतारः नो चेत् नेत्री नेत्र्यौ नेत्र्यः. कृष क्रोष्टुम् इति भवति. तत्र इत्यस्य स्थाने ऋ इति स्थापयामश्चेत् क्रोष्टृ इति तृच् प्रत्ययान्त रूपम्. क्षिप क्षेप्तुम् क्षेप्तृ. ऋ हर्तुम् हर्तृ. त्रै त्रातुम् त्रातृ. हन हन्तुम् हन्तृ. ब्रू वक्तुम् वक्तृ. कृ कर्तृम् कर्तृ. दा दातुम् दातृ. क्रुध क्रोद्धुम् क्रोद्धृ. कथ कथयितुम् कथयितृ. गई गातुम् गातृ. लभ लब्धुम् लब्धृ. गम गन्तुम् गन्तृ. अतः तुम प्रत्ययान्त रूपं कृत्वा इत्यस्य स्थाने रु इति स्थापयामश्चेत् तृच् प्रत्ययान्त रूपं भवति. If you are more comfortable with trich, you can then you probably know how to create the forms. But if you are more comfortable with tumun pratyaya, which I think is the case with most of us, then you just do a tumun pratyayanta form, get rid of rikaram sthapayantu, tatra trich pratyayanta rupam siddhyati. एतत् सर्वं तृच् प्रत्ययस्य विषये अस्ति. अत्र संशयः अस्ति चेत् वदन्तु, नो चेत् अग्रे गच्छामः. समानप्रश्नः अस्ति. अत्र नपुंसकरूपं कथं भवति? धातृ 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 शब्दवत् भवति. धातृ धातॄणि धातॄणि तथैव नेतृ नेतॄणि नेतॄणि. अनन्तरं तृतीया आरभ्य पुल्लिङ्गवत्. पुल्लिङ्गवत्. आम्, अस्तु. तत्र पुल्लिङ्गवत् विकल्पेन भवति. धातृ शब्दस्य तृतीया एकवचनं धात्रा तथा धातृणा द्वे अपि स्तः. अतः
तथैव नेतृशब्दस्य अपि तथैव भवति। महोदय अत्र वदतु। पूर्वं तु नुवुन् विषये वक्तं क्षम्यतां, तदानीं न श्रुतं, पुनरेकवारं वदतु। पूर्वं श्रूयते वा इदानीं? श्रूयते। पूर्वं तु नुवुन् प्रत्ययस्य विषये उक्तं, तत्रापि कर्ता एव अन्ततो गत्वा कर्ता एव आगच्छति। अत्रापि तृच् प्रत्यये तस्य रूपभिन्नता अस्ति। यथा पूर्वं भ्रू इति धातुं स्वीकृत्य वाचकः वा किमासीत्? वाचकः, अत्र वक्ता इति रूपं सिद्ध्यति, परन्तु अनयोर्मध्ये को भेदः? न, कोऽपि भेदः नास्ति। तृच् प्रत्ययः तथा ण्वुल् प्रत्ययः उभयोः तु समानः एव अर्थः। यथा सूर्य इत्यस्य अनेकानि नामानि सन्ति, so there are synonyms, सर्वन् synonyms, so one word can have multiple meanings, तथैव अत्रापि अस्ति। ण्वुल् प्रत्ययस्य तृच् प्रत्ययस्य समानः एव अर्थः। क्रियायाः कर्ता इत्यस्मिन् अर्थे उभयोः प्रत्यययोः प्रयोगः भवति। तव्यत् अनीयर्वत्। आम्, सम्यक्, that's the next slide in fact, तव्यत् and अन्यर्। अस्तु, तर्हि अन्यः प्रश्नः अस्ति वा? अस्तु, तर्हि तव्यत् अनीयर् प्रत्ययौ दृष्ट्वा अद्य समापयामः। तव्यत् तथा अनीयर्, सो यथा ण्वुल् नो चेत् तृच् उभयोः प्रत्ययोः अर्थौ समानौ, तथैव तव्यत् तथा अनीयर् उभयोः प्रत्ययोः समानौ अर्थौ स्तः। कः अर्थः? So this is slightly complex statement. I'll try to explain it. विधिं दर्शयितुं सर्वेभ्यः धातुभ्यः कर्मणि भावे प्रयोगे कर्मपदस्य विशेषणं नो चेत् क्रियायाः भावः अस्मिन् अर्थे तव्यत् अनीयर् प्रत्ययो भवतः। So let me explain it one by one. So first of all, सर्वेभ्यः धातुभ्यः, the second part. अतः तव्यत् तथा अनीयर् उभयोरपि प्रत्ययौ सर्वेभ्यः धातुभ्यः भवन्ति। विधिं दर्शयितुं, विधि इत्युक्ते आज्ञा, नो चेत् प्रार्थना, नो चेत् आमन्त्रणं, नो चेत् आशीर्वाद, एतत् सर्व विधि अस्ति इति वदामः। लोट् लकारस्य नो चेत् विधिलिङ्ग् लकारस्य प्रयोगः विधिं दर्शयितुं भवति, तस्मिन् एव अर्थे तव्यत् नो चेत् अनीयर् प्रत्यययोः प्रयोगः भवति। So for all the cases where you can apply a lot lakar or a vidhiling lakar, you can apply a tavyat or an aniyar pratyaya. परन्तु केवलं कर्मणि प्रयोगे नो चेत् भावे प्रयोगे एव भवति, कर्तरि प्रयोगे तस्य अर्थ प्रयोगः न भवति। स्पष्टीकरिष्यामि। कस्मिन् अर्थे भवति? कर्मपदस्य विशेषणं नो चेत् क्रियायाः भावः। यदि सकर्मकः धातुः अस्ति, कर्मणि प्रयोगः अस्ति, तर्हि कर्मपदस्य विशेषणं, यदि अकर्मकः धातुः अस्ति, भावे प्रयोगः अस्ति, तर्हि क्रियायाः भावः। इत्यस्मिन् अर्थे एतयोः प्रत्यययोः प्रयोगः कृतः दृश्यते। उदाहरणं पश्यामश्चेत् स्पष्टं भवेत्। क्रमेण पश्यामः। रामः पाठं पठतु इति कर्तरि प्रयोगः। तस्य कर्मणि, so you cannot directly apply a tavyat here because tavyat is only applicable कर्मणि तथा भावे प्रयोगे एव तस्य प्रयोगः भवति, कर्तरि प्रयोगे न भवति। रामः पाठं पठतु इति लोट् लकारः अतः विधि अस्ति, कर्तरि प्रयोगः अस्ति। सर्वप्रथमं तस्य कर्मणि प्रयोगे परिवर्तनं कुर्मः। रामेण पाठः पठ्यताम्। इदानीं तस्य पठ्यताम् इत्यस्य स्थाने तव्यत् प्रयोगस्य प्रयोगं कृत्वा प्रत्ययस्य प्रयोगं कृत्वा रामेण पाठः पठितव्यः, नो चेत् रामेण पाठः पठनीयः। अतः पठितव्यः इति कर्मपदस्य विशेषणमस्ति। कः पठितव्यः? पाठः पठितव्यः। सो पठितव्य इज अ विशेषण, पाठ is a karma pada which is now in prathama because of karmani prayoga. अतः रामेण पाठः पठितव्यः इत्यत्र तव्यत् प्रयोगस्य प्रत्ययस्य प्रत्यान्तस्य प्रयोगः कर्मपदस्य विशेषणम् अनेन स्वरूपेण भवति। साधुः तपेत् कर्तरि प्रयोगः विधिलिङ्ग् लकारः अस्ति अत्र। यू कैन यूज एनी ऑफ देम, लोट् लकार और विधिलिङ्ग् लकार। कर्मणि प्रयोगे साधुना तप्येत।
तत्र तव्यत् नो चेत् अनियर् प्रत्ययस्य प्रयोगं कृत्वा साधुना तप्तव्यं नो चेत् साधुना तपनीयम्। अत्र क्रियायाः भावः इत्यस्मिन् अर्थे तप्तव्यं नो चेत् तपनीयम् एतयोः प्रयोगः तु क्रियायाः भावः इत्यस्मिन् अर्थे भवति, यतः अत्र भावे प्रयोगः दृश्यते। तव्यत् प्रत्ययः सेट् अस्ति, अनियर् प्रत्ययः अनिट् अस्ति। पूर्वं यथा दृष्टं णुबुल् इति अनिट्, तृच् इति सेट् अर्थौ समानौ, तथैव अत्रापि तव्यत् इति सेट्, अनियर् इति अनिट् अर्थौ तु समानौ। पठ प्लस तव्यत् इत्यत्र सेट् धातु अस्ति पठ, अतः पठितव्य इति भवति, परन्तु अनियर् प्रत्ययस्य विषये प्रत्ययः स्वयं अनिट् अस्ति, अतः सेट् धातु अस्ति। सेट् धातु यद्यपि भवति तदापि तत्र इडागमः न भवति, पठनीय इति रूपं सिद्ध्यति। अनिट् धातु अस्ति चेत् कुत्रापि इडागमः न भवति, तव्यत् प्रत्ययस्य विषये अपि न भवति, अनियर् प्रत्ययस्य विषये अपि न भवति। हृ प्लस तव्यत् हर्तव्य, हृ प्लस अनियर् हरणीय, एतादृशं रूपं सिद्ध्यति। पुल्लिङ्गे रामशब्दवत्, स्त्रीलिङ्गे रमाशब्दवत्, नपुंसकलिङ्गे फलशब्दवत् अस्य रूपाणि भवन्ति। सः रामेण पाठः पठितव्यः, रामेण गीता पठितव्या, रामेण पुस्तकं पठितव्यं, तथैव पठनीयः पठनीया पठनीयम्, एतादृशम् अस्य रूपाणि भवन्ति। एतेषां रूपसिद्धेः विषये पश्यामः। तव्यत् प्रत्ययस्य रूपसिद्धि कथं भवति? So now I am going to explain the actual rules. In the previous two cases I gave you some shortcuts. ऋल् प्रत्ययस्य रूपं कुर्मश्चेत् णिच् प्रत्ययान्त रूपं करोतु, त्रिच् प्रत्ययस्य रूपं कर्तुम् इच्छामश्चेत् तुमुन् प्रत्ययान्त रूपं करोतु. So all these were shortcuts, but for tavyat, instead of giving a shortcut, I am going to give you a ready-made rule, and then we will use tavyat pratyaya as a shortcut a little bit later. tavyat pratyayस्य रूपं कथं भवति? अत्रापि प्रायः तुमुन् प्रत्ययस्य प्रयोगं कृत्वा एव. Okay, we'll use तुमुन् प्रत्यय here and we'll learn in details a little bit later. So धातोः तुमुन् प्रत्ययान्त रूपं कृत्वा, so here also I am going to give you a shortcut. तुमुन् प्रत्ययान्तस्य प्रत्ययान्त रूपं कृत्वा इत्यस्य स्थाने अव्यत् इति स्थापयामः. So in aniyar I think I'll give you a detailed prakriya. So यथा लिख लेखितुम्, इत्यस्य स्थाने अव्य इति स्थापयामश्चेत् लेखितव्य, लेखितव्यः, लेखितव्या, लेखितव्यम् इति रूपाणि. कानिचन उदाहरणानि अत्र निर्दिष्टानि सन्ति. नी नेतव्यम्, नेतव्यः, नेतव्या, नेतव्यम्. कृश क्रोष्टुम् इति भवति क्रोष्टव्य, क्षिप क्षेप्तुम् इति भवति क्षेप्तव्य, हृ हर्तुम् इति भवति हर्तव्य, त्रै त्रातव्य, हन हन्तव्य, ब्रू वक्तव्य, लभ लब्धव्य, कृ कर्तव्य, दा दातव्य, कृध क्रोद्धव्य, कथ कथयितव्य. अनेन प्रकारेण तुमुन् प्रत्ययान्त रूपं कृत्वा, सो इट्स वेरी सिमिलर टू तृच्, तुमुन् प्रत्ययान्त रूपं कृत्वा इत्यस्य स्थाने अव्य इति स्थापयामश्चेत् तव्यत् प्रत्ययान्त रूपं भवति. नेतव्यः, नेतव्या, नेतव्यम् इति रूपाणि भवन्ति. पुल्लिङ्गे बाल शब्दवत्, स्त्रीलिङ्गे माला शब्दवत्, नपुंसकलिङ्गे फल शब्दवत् रूपाणि सिद्ध्यन्ति. सो दिस इज ऑल अबाउट तव्यत्. अनियर् प्रत्ययानां विषये यदहम् उक्तम्, अत्र विस्ताररूपेण अहं प्रक्रियां प्राय पाठयिष्यामि. अनियर् प्रत्ययस्य रूपसिद्धिः कथं करणीया? धातौ गुणादेशं कृत्वा अनन्तरम् अनीय इति योजयतु. पूर्वस्मिन् एकस्मिन् वर्गे गुणादेशः इति किम् इति विस्तारेण अस्माभिः दृष्टं, परन्तु पुनरेकवारं वदामि. गुणादेश इज अ प्रोसेस इन विच धातौ यदि अन्तिमवर्णः इकारः नोचित् ईकारः अस्ति तर्हि तस्य एकारः भवति. धातौ अन्तिमवर्णः यदि उकारः नोचित् ऊकारः अस्ति तर्हि तस्य ओकारः भवति. धातौ अन्तिमवर्णः ऋकारः नोचेत् ऋकारः अस्ति तर्हि तस्य अर् भवति. See the left hand side column of that table. So the last letter of dhatu is converted into a different letter. ह्रस्वः दीर्घः इकारः एकारः भवति.
ह्रस्वः दीर्घः उकारः ओकारः भवति, ह्रस्वः दीर्घः ऋकारः अर् इति भवति, तस्य नाम गुणादेशः। धातोः उपधावर्णे अपि किञ्चित् परिवर्तनं भवति। उपधा इत्युक्ते अन्तिमवर्णात् पूर्वः वर्णः, सेकेंड लास्ट लेटर इज कॉल्ड उपधा। धातौ उपधा वर्णः यः अस्ति तत्रापि परिवर्तनं भवति, परन्तु तत्र केवलं ह्रस्व वर्णस्य एव परिवर्तनं भवति। द सेम ट्रांजिशन बट इट हैपेंस ओनली फॉर द ह्रस्व लेटर। सो अंतिम वर्ण कैन बी ई और ई, तस्य एकारः भवति, परन्तु उपधा वर्णः इकारः अस्ति चेदेव एकारः भवति, ईकारः अस्ति चेत् एकारः न भवति। तथैव उपधा वर्णः उकारः अस्ति चेत् ओकारः भवति, ऋकारः अस्ति चेत् अर् भवति। अतः धातौ अन्तिमवर्णः ह्रस्व नो चेत् दीर्घः अस्ति चेत् तस्य परिवर्तनं भवति। ओन्ली ई उ एंड रू, नॉट अदर्स। उपधा वर्णः ह्रस्व इकार उकार ऋकार अस्ति चेत् तस्य परिवर्तनं भवति। सो दिस ट्रांसफॉर्मेशन इज कॉल्ड गुणादेश। अनियर् प्रत्ययान्त रूपं कर्तुम् एतादृशं गुणादेशं कृत्वा अनन्तरम् अनीय इति तत्र स्थापयामश्चेत् रूपं सिद्ध्यति। उदाहरण, सो इफ द word does not qualify for a gunadesh, यदि गुणादेशः न भवितुमर्हति तत्र किमपि नास्ति। फॉर एग्जांपल दा इत्यत्र गुणादेशः न भवितुमर्हति, सो यू जस्ट अप्लाई अनीय, दानीय, पानीय। पठ, तत्रापि ठकारः अस्ति अन्ते, गुणादेशः न भवितुमर्हति, पठनीय। अतः यत्र यत्र गुणादेशः न भवति तत्र तत्र केवलम् अनीय इति योजयतु। अनिट् प्रत्ययः अस्ति, अतः इडागमस्य अपि प्रसक्तिर्नास्ति। यत्र यत्र गुणादेशः अस्ति तत्र तत्र गुणादेशं कृत्वा अनन्तरम् अनीय इति योजयतु। उदाहरणं पश्यामः। नी इति धातुः अस्ति, अन्तिमवर्णः दीर्घ इकारः अस्ति, तस्य गुणादेशं कृत्वा ने प्लस अनीय यान्तवान्तादेश नयनीय। भू इत्यस्य उकारः ओकारः भवति, भो प्लस अनीय पुनरेकवारं यान्तवान्तादेशं कृत्वा भवनीय। कृ ऋकारः अस्ति, तस्य अर् इति भवति, कृ तस्य कर् प्लस अनीय णत्वं कृत्वा करणीय। लिख, तत्र अन्तिमवर्णः खकारः अस्ति, परन्तु उपधा वर्णः ह्रस्व इकारः अस्ति, दीर्घः नास्ति। अतः तत्रापि गुणादेशं कृत्वा लेख इकारस्य गुणादेशः इकारः, लेख प्लस अनीय लेखनीय। अनेन प्रकारेण रूपाणि सिद्ध्यन्ति। अतः यत्र यत्र गुणादेशः भवितुम् अर्हति तत्र तत्र गुणादेशं कृत्वा अनीय इति योजयामः। यत्र यत्र गुणादेशः न भवति तत्र तत्र गुणादेशं न कृत्वा तादृशम् एव अनीय इति योजयामश्चेत् अनीयर् प्रत्ययान्त रूपं सिद्ध्यति। कानिचन उदाहरणानि पश्यामः। कृष्णेन फलं खादितव्यं नो चेत् खादनीयम्। सर्वत्र स्मरन्तु, कर्मणि नो चेत् भावे प्रयोगे एव अस्य एतयोः प्रत्ययोः प्रयोगः करणीयः। कर्तरि प्रयोगे एतेषां प्रयोगः भवितुं न अर्हति। अतः कृष्णेन फलं खादितव्यं, खादितुम् इति तुमन् प्रत्ययान्तरूपं, तत्र इति निष्कास्य व्य इति स्थापयामश्चेत् खादितव्य। फल इति नपुंसकलिङ्गम्, अतः खादितव्यम् इति नपुंसकलिङ्गम्। खादनीयम् इत्यत्र खाद इति धातुः, तत्र गुणादेशः न भवितुमर्हति, अतः अनीय इति योजयामश्चेत् खादनीयम्। कृष्णेन फलं खादितव्यम्, कृष्णेन फलं खादनीयम्। कृष्ण शुड ईट द फ्रूट, अर्थः समानः अस्ति। द्वितीयम् उदाहरणं पश्यामः। अहं पठितव्यां नो चेत् पठनीयां पुस्तिकां नयामि। अत्र प्रायः कर्तरि प्रयोगः अस्ति इति दृश्यते, अहं नयामि, परन्तु तद् भिन्नं वाक्यमस्ति। मूलरूपेण किमस्ति? पुस्तिका पठनीया, मया नो चेत् त्वया नो चेत् सर्वैः पुस्तिका पठनीया, ताम् अहं नयामि। सो देयर आर टू कंप्लीटली डिफरेंट सेंटेंसेस। यस्मिन् वाक्ये अनियर् प्रत्ययस्य प्रयोगः मूलरूपेण कृतः अस्ति तद् वाक्यं तु कर्मणि प्रयोगे एव अस्ति। मया पुस्तिका पठनीया, ताम् अहं नयामि। देन् यू कंबाइन देम,
पुस्तिका इति द्विवचने द्वितीयायां गच्छति, अतः तस्य विशेषणं पठनीय अपि द्वितीयायामेव भवति। अहं पठितव्यां नो चेत् पठनीयां पुस्तिकां नयामि। धर्तव्यायाः नो चेत् धरणीयायाः मालायाः सुगन्धेन भ्रमराः आगच्छन्ति। अत्रापि किमस्ति, वाक्यद्वयं किमस्ति, माला धर्तव्या, माला मया नो चेत् ईश्वरेण धर्तव्या, तस्याः मालायाः सुगन्धेन भ्रमराः आगच्छन्ति। मिलित्वा किं भवति, धर्तव्यायाः नो चेत् धरणी धर्तव्या इति मूलशब्द, तत्र याः इति योजयामः। सो देयर इज अ रिपीटेड या, मेनी टाइम्स पीपल गेट कंफ्यूज्ड, इट इज नॉट धरणीयाः, इट इज धरणीयायाः। सो द मूल शब्द धरणीया इति अस्ति, तस्य षष्ठी एकवचनम् अस्ति धरणीयायाः, तथैव धर्तव्यायाः मालायाः सुगन्धेन भ्रमराः आगच्छन्ति। दातव्यस्य नो चेत् दानीयस्य धनस्य गणना मास्तु। धनं दातव्यं, मया दातव्यं, भवता दातव्यं, केनापि दातव्यं, तस्य गणना मास्तु। अतः दानीयस्य नो चेत् दातव्यस्य धनस्य गणना मास्तु। गन्तव्ये नो चेत् गमनीये स्थले किं किं वर्तते। स्थलं गमनीयम् अस्ति, मया गमनीयम् अस्ति, सर्वैः गमनीयम् अस्ति स्थलं, तत्र किं किं वर्तते। गमनीये नो चेत् गन्तव्ये स्थले किं किं वर्तते। एतादृशं तव्यत् तथा अनियर प्रत्ययानां प्रयोगः कर्मपदस्य विशेषणरूपेण नो चेत् क्रियायाः भावरूपेण भवति। So here we complete the tavyat and aniyar forms. It's already 12 o'clock, 12:30 I think in India. So we will stop here. Atra kutrapi prashnaः santi chet vadantu, no chet श्वस्तन वर्गे क्त्वा ल्यप् ल्युट् तुमुन् क्तवतु शत्रु शानच् एतेषां सर्वेषां प्रत्ययानां विषये विस्तारेण अध्ययनं कुर्मः. So today we studied the Pithika, we studied some important rules that you can apply for all krut pratyayah. तदनन्तरम् अस्माभिः वुल् तृच् तव्यत् तथा अनियर् एतेषां चतुर्णां प्रत्ययानां विस्तारेण अध्ययनं कृतं. श्वः प्रायः अन्येषां 10 वा 15 प्रत्ययानां विस्तारेण अध्ययनं कुर्मः. अन्येषामपि केषाञ्चन प्रत्ययानां विषये संक्षेपेण दृष्ट्वा अध्ययनं समापयामः. So after the class, I think Nivedita Bhagini will give you the video. If possible, please listen to the video today itself, so that tomorrow, if you have any questions, you can ask them at the beginning of the class tomorrow. Otherwise, we can start with the new material tomorrow. अत्र कुत्रापि संशयः अस्ति चेत् अवश्यं वदतु. अनन्तरमपि संशयः मनसि आगच्छति चेत् ईमेल् द्वारा पृच्छतु. अहं यथाशीघ्रम् उत्तरं दास्यामि, नो चेत् श्वस्तनवर्गे स्पष्टीकरिष्यामि. एकः लघुप्रश्नः, अत्र गुणादेशः इति यदस्ति तत्तु सर्वदा प्रयोक्तव्यः एव भवति किल, तव्यत् अनियर् इत्येव न? न, सर्वत्र न भवति, केषुचन एव प्रयोगेषु भवति. तव्यत् इत्यत्र न भवति, अनियर् इत्यत्र अनियर् तव्यत् इत्यत्र अपि भवति, अनियर् इत्यत्र अपि भवति, परन्तु सर्वेषु एव प्रत्ययेषु भवति, एतादृशं न. यतोहि लिख् इति धातोः लेख इति एव साधारणतया उपसिद्धिः भवति अन्ततो. तथा नास्ति. त्वा प्रत्ययं पश्यामश्चेत् किं भवति, लिखित्वा भवति वा लेखित्वा भवति? लिखित्वा भवति किल. सर्वेषां प्रत्ययानां विषये न भवति, केषाञ्चन एव प्रत्ययानां विषये भवति. सो इट्स् नाट् वेरी ईजी. तो यत्र यत्र भवति तत्र तत्र अहं वदामि, यत्र यत्र न भवति तत्रापि वदामि, परन्तु सर्वत्र तु न भवति. धन्यवादः. अन्यापि प्रश्नः अस्ति चेत् कृपया पृच्छतु, नो चेत् शान्तिमन्त्रं पठित्वा समापयामः. अस्तु, तर्हि अद्य समापयामः. श्वः अपि अस्मिन्नेव समये अन्येषां प्रत्ययानां विषये अध्ययनं कृत्वा विषयं समापयामः. अज्ञानतिमिरान्धस्य, let me open the
अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै पाणिनये नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। मृदपि च चन्दनम् अस्मिन् देशे, ग्रामो ग्रामः सिद्धवनम्। मृदपि च चन्दनम् अस्मिन् देशे, ग्रामो ग्रामः सिद्धवनम्। यत्र च बाला